वृंदावन बिहारी लाल की जय। जय जय श्री राधे। हरि शरणम। श्रीमद्भागवत महापुराण प्रथम स्कंध अथ एकादशोऽध्यायः। सच्चिदानंद रूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। द्वारिका में कृष्ण भगवान का राजोचित स्वागत सत्कार होता। शूत उवाच आनर्तान् सौपव्रज्य स्ववृद्धान् जनपदान् स्वकान् दद्मो दर्वरं तेषां विषादं समयन्निव स उच्चकासे धवलो दरोदरो सुरुक्रमास्या धरसोडसोडिमा दाध्यायमाना करकंज संपुटे यथाब्जखंडे कलहंसोत्सरः तपस्त्रनिरदं जगद्भयभयावहं प्रत्युद्यदु प्रजा सर्वा भर्तृदर्शनलालसा तत्त्वोपनीतबलयो रविर्दीपा विवादिता आत्मा रामं पुण्यकामं निजलाभेन नित्यदा प्रत्युत्फुल्लमुखा प्रोचुर हर्षगदगदया गिरा पितरं सर्वसुहृदं कवितारमिवार्भका दत्तास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वेदिञ्च सुरेन्द्रवन्दितं परायणं चैवमिहेच्छतां परं न यत्र कालः प्रभुवेत्परा प्रभु भवाय नस्तम्भ विश्वभावना त्वमेव माता सुहृत्पते पिता तं सद्गुरुं नः परमं च दैवतं यस्यानुवृत्ता कृतनो बभूव औसनाथा भवतास्म यद्वयं त्रयविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्ध निरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्यं भुजाक्षा प्रसारभूं भवान् कुरुन्वधुनवात सुहृद्दीक्षया तत्रार्धकोटि प्रतिमा क्षणो भवेत् रविं विनाट्रो रिवनस्तवाचता इति चोदी ऋतावाचः प्रजानां भक्तवत्सलः सर्वानो अनुग्रहं दृष्ट्वा वितरमनप्रावितत्पुरीं मद्भोजनसारहारः कुकुरान्धकवृष्टिभिः आत्मतुल्यबलैर्गुप्तां नागरिभोगावतीमिव सर्वतुर्सर्वविभुव पूर्णवृक्षलताश्रमै उद्यानोपवनारामै वृत्तपद्माकरश्रियं गोपुरद्वारमार्गेण कृतकौतुकतोरणां चित्रध्वजपताकाग्रै रन्तप्रतिहतातपां सम्मार्जितमहामार्ग रथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाच्युताङ्कुरै द्वारे द्वारे गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां कुण्डकुम्भैर्बलभिर्धूपदीपकैः निशम्यपृष्ठभायान्तं वसुदेवो महामना अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चानुदेशनश्च शाम्भोजाम्बवतीसुतः प्रहर्तवेगोच्छसितः शयनासनभोजना वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः संतुर्यनिनादेन ब्रह्मघोषेण चादता प्रत्यग्जगमूर्तैरिष्टा प्रणयागतसाधुसा वारमुख्या च सत्सो ज्ञानैस्तद्दर्शनोत्सुका दशत्कुण्डलनिर्भात अपोलोगतनश्रियः नटनर्तकगन्धर्वा सूतमागधवन्दिरः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवान् तत्र बन्धूनां पौराणाम् अनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मादधे प्रवाभिवादनाश्लेष करस्पर्शस्मृतिक्षणैः आश्वास्य चास्पाकेभ्यो वरैश्चाभिमतैर्विभु स्वयं च गुरुभिर्विप्रैः सदारैस्तैर्विरैरपि आशीर्भिर्युज्यमानोन्नैर्बन्धुभिश्चापि सत्पुरं राजमार्गं गते कृष्णे द्वारकाया कुलस्त्रियः कर्माण्यारुरुर्विप्र तदीक्षण बहुसवा नित्यं निरीक्षबाणानां यद्यपि द्वारकौकसां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतं श्रिय
यो निवासो यस्योरः पानपात्रं मुखं दशां बाहवो लोकपालानां सारंगाणां पदाम्बुजं शीतातपत्रविजनैरुपस्थितः प्रसूनवर्तेर्विवर्तितः पते पिशङ्गवासा वनमालया बभौ गणो यथार्को डुपचापवैद्युतै प्रविष्टस्थो गृहीन् पित्रो परिस्वक्तः सुमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा तापुत्रमङ्कमारोप्य स्नेहस्मत्पयोधरा हर्षविह्वलितात्पादः शिशुर्नेत्रजैर्जलैः अथा विचस्वभवनं सर्वकामबलोत्तमं प्रासादा यत्र भक्तीनां सहस्राणि च षोडश पत्न्यः पतिं क्रोशगृहानुपागतं विलोकसञ्जातमनो महोत्सवा उत्तस्थो राडात् शासनास्यात् शाकम्भृतैर्वीडितलोचनाननाः परमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावा परिदेभिरीपतिं निरुद्धमप्यास्त्रपदं पुण्यत्र्योर्विलज्जतीनां भृगुवर्यवैक्लवात् यदप्यसौ पार्श्वगतो रहो तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काभिर्भीत तत्पदा चलापि यक्षेर्न जहाति करहि चेत् एवं नृपाणां चित्भारजन्मना पक्षो ह्रीभिः परवृत्ततेजसां विधाय वैरं सुसुनो यथानलं वितोवधेनो परतो निरायुध स एष नरलोकेऽस्मिन् अवतीर्णः स माया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुना बलबलगुहास व्रीडावलोकनीतो वदनोऽपि यासां सम्मोह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितं कोकैर्नशेको तमयं मन्यते लोको यशङ्गमपि सङ्गिनं तमयं मन्यते लोको यशङ्गमपि सङ्गिनम् आत्मोपप्येन मनुजं व्याप्रणवानं चितो बुध ये एतदीश न भीषस्य प्रत्यस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया न मे निरेबला मूढा स्त्रैणं चानुप्रतङ्ग्रः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। प्रेम से बोले भक्तवत्सल भगवान की जय। वृंदावन बिहारी लाल की जय। श्री राधा रानी सरकार की जय। श्रीमद् भागवत महापुराण की जय। नमः पार्वती पतये हर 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 महादेव। जय जय